गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्मः तस्मै श्रीगुरवे नमः। श्री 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 मारुल रामकृष्ण गुरुदेवताये नमो नमः। व्योमवत् बहिरन्तरस्थित अक्षरम् अखिलात्मकं केवलं निजशुद्धमेकमजन्म हि प्रतिरूपकं ब्रह्मतत्त्वविनिश्चयं निरतानुमोदसुबोधकं प्रातरेव हि मानसान्तर्भावयेद्गुरुपादुकाम्। व्योमवत् बहिरान्तरस्थित अक्षरम् अखिलात्मकं केवलं निजशुद्धमेकमजन्म हि प्रतिरूपकं ब्रह्मतत्त्वविनिश्चयं निरतानुमोदसुबोधकं प्रातरेव हि मानसान्तर्भावयेद्गुरुपादुकाम्। గురువు యొక్క ఆచరణములు చరణములు బాలా త్రిపుర సుందరి యొక్క చరణములు అమ్మవారి పాదపద్మములకు నమస్కారం. జై బాలా.